अथैकत्रिंशः सर्गः। एवम् श्रुत्वा स संवादम् लक्ष्मणः पूर्वमागतः बाष्पपर्याकुलमुखः शोकम् सोढुमशक्नुवन् सभ्रातुश्चरणौ गाढम् निपीड्य रघुनन्दनः सीतामुवाचाति येषाम् राघवम् च महाव्रतम् यदि गन्तुम् कृता बुद्धिर्वनम् मृगगजायुतम् अहन्त्वानुगमिष्यामि वनमग्रे धनुर्धरः मया समेतोरण्यानि रम्याणि विचरिष्यसि पक्षिभिर्मृगयूथैश्च सङ्घुष्टानि समन्ततः न देवलोकाक्रमणम् नाम रत्वमहम् वृणे ऐश्वर्यम् चापि लोकानाम् कामयेन त्वया विना एवम् ब्रुवाणः सौमित्रिर्वनवासाय निश्चितः रामेण बहुभिः सान्त्वैर्निषिद्धः पुनरब्रवीत् अनुज्ञातस्तु भवता पूर्वमेव यदस्म्यहम् किमिदानीम् पुनरपि क्रियते मे निवारणम् यदर्थम् प्रतिषेधो मे क्रियते गन्तुमिच्छतः एतदिच्छामि विज्ञातुम् संशयो हि ममानघा ततो ब्रवीन्महातेजा रामो लक्ष्मणमग्रतः स्थितम् प्राग्गामिनम् धीरम् याचमानम् कृताञ्जलिम् स्निग्धो धर्मरतो धीरः सततम् सत्पथे स्थितः प्रियः प्राणसमो वश्यो विजेयश्च सखा च मे मयाद्य सह सौमित्रे त्वयि गच्छति तद्वनम् को भजिष्यति कौसल्याम् सुमित्राम् वा यशस्विनीम् अभिवर्षति कामैर्यः पर्जन्यः पृथिवीमिव स कामपाशपर्यस्तो महातेजा महीपतिः सा हि राज्यमिदम् प्राप्य नृपस्याश्वपतेः सुता दुःखितानाम् सपत्नीनाम् न करिष्यति शोभनम् न भरिष्यति कौसल्याम् सुमित्राम् च सुदुःखिताम् भरतो राज्यमासाद्य कैकेय्याम् पर्यवस्थितः तामार्याम् स्वयमेवेह राजानुग्रहणेन वा सौमित्रे भरकौसल्यामुक्तमर्थमुमञ्चर एवम् मयि च ते भक्तिर्भविष्यति सुदर्शिता धर्मज्ञगुरुपूजायाम् धर्मश्चाप्यतुलो महान् एवम् कुरुष्व सौमित्रे मत्कृते रघुनन्दन अस्माभिर्विप्रहीणाया मातुर्नो न भवेत् सुखम् एवमुक्तस्तु रामेण लक्ष्मणश्लक्ष्णया गिरा प्रत्युवाच तदा रामम् वाक्यज्ञो वाक्यकोविदम् तवैव तेजसा वीरभरतः पूजयिष्यति कौसल्याम् च सुमित्राम् च प्रयतो नास्ति संशयः यदि दुःस्थो न रक्षेत भरतो राज्यमुत्तमम् प्राप्य दुर्मनसा वीरगर्वेण च विशेषतः तमहम् दुर्मतिम् क्रूरम् वधिष्यामि न संशयः तत्पक्षानपि तान् सर्वान् स्त्रैलोक्यमपि किन्तु सा कौसल्या बिभ्रयादार्या सहस्रम् मद्विधानपि यस्याः सहस्रम् ग्रामाणाम् सम्प्राप्तमुपजीविना तदात्मभरणे चैव मम मातुस्तथैव च पर्याप्ता मद्विधानाम् च भरणाय मनस्विनी कुरुष्व मामनुचरम् वैधर्म्यम् नेह विद्यते कृतार्थोऽहम् भविष्यामि तव चार्थः प्रकल्प्यते धनुरादाय सगुणम् खनित्रपिटकाधरः अग्रतस्ते गमिष्यामि पन्थानम् तव दर्शयन् आहरिष्यामि ते नित्यम् मूलानि च फलानि च वन्यानि च तथान्यानि स्वाहार्हाणि तपस्विना भवांस्तु सह वैदेह्या गिरिसानुशरंस्यसे अहम् सर्वम् करिष्यामि जाग्रतः स्वपतश्च ते रामस्त्वनेन वाक्येन सुप्रीतः प्रत्युवाच तम् व्रजा पृच्छस्व सौमित्रे सर्वमेव सुहृज्जनम् ये च राज्ञो ददौ दिव्ये महात्मा वरुणः स्वयम् जनकस्य महायज्ञे धनुषी रौद्रदर्शने अभेद्ये कवचे दिव्ये तूणी चाक्षय्यसायकौ आदित्यविमलाभौ द्वौ खड्गौ हेमपरिष्कृतौ सत्कृत्य निहितम् सर्वमेतदाचार्य सद्मनि सर्वमायुधमादाय क्षिप्रमाव्रज लक्ष्मण ससुहृज्जनमामन्त्र्य वनवासाय निश्चितः इक्ष्वाकुगुरुमागम्य जग्राहायुधमुत्तमम्
तद्दिव्यम् राजशार्दूलः सत्कृतम् माल्यभूषितम् रामाय दर्शयामास सौमित्रिः सर्वमायुधम् तमुवाचात्मवान् रामः प्रीत्या लक्ष्मणमागतम् काले त्वमागतः सौम्यकाङ्क्षिते मम लक्ष्मण अहम् प्रदातुमिच्छामि यदिदम् मामकम् धनम् ब्राह्मणेभ्यस्तपस्विभ्यस्त्वया सह परन्तप वसन्तीह दृढम् भक्त्या गुरुषु द्विजसत्तमाः तेषामपि च मे भूयः सर्वेषाम् चोपजीविनाम् वसिष्ठपुत्रम् तु सुयज्ञमार्यम् त्वमानयाशु प्रवरम् द्विजानाम् अपि प्रयास्यामि वनम् समस्तानभ्यर्च्य शिष्टानपरान् द्विजातीन् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 31 सर्गः।